ह्लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिम् आदधति भारती कवेर्जयति। गतदिने परम्परितरूपकस्य विषये विचारः आसीत्। तत्र परम्परितरूपकं द्विधा भवति। श्लिष्टशब्दनिबन्धनम् अश्लिष्टशब्दनिबन्धनं च। एतद्द्वयमपि पुनः मालारूपेण केवलरूपेण च भवति। तत्र मालारूपं परम्परितरूपकं विचारितम्। श्लिष्ट शब्द निबंधने रूपके आरोप विषयस्य आरोप्यमानस्य च उपस्थितिः एकेन शब्देन भवति। किन्तु अश्लिष्ट परम्परित रूपकं यद् भवति तत्र आरोप्यमानस्य आरोप विषयस्य च वाचकौ शब्दौ भिन्नौ भवतः। वाचकं भेदभाग भवति। तो भेदभाजि वाचके सति अपि परम्परित रूपकं भवति। एतस्य उदाहरणम् आलानं जयकुञ्जरस्य इत्यादि पद्यं प्रदर्शितम्। अत्र जय शब्देन आरोप विषयः परपराभवः उक्तः। कुञ्जर शब्देन गजरूपः आरोप्यमानः अर्थः उक्तः। एवं आरोप विषयस्य वाचकः शब्दः जय शब्दः, आरोप्यमानस्य वाचकः कुञ्जर शब्दः। एवमेव आरोप विषयस्य राजभुजस्य बोधकः भुज शब्दः, आलान सेत्वादयः शब्दाः आरोप्यमानानां बोधकाः सन्ति। अत्र काव्यप्रकाशकारः लिखति भिन्न शब्दवाच्यस्य जयादेः कुञ्जरत्वाद्यारोपे सति यदा जये कुञ्जरत्वस्य आरोपः क्रियते तदा राजनि आलानत्वस्य आरोपः युज्यते। एवं जये कुञ्जरत्वस्य आरोपः राजभुजे आलानत्वारोपस्य कारणं भवति। एवमेव विपदि वारिधित्वस्य आरोपः राजनि सेतुत्वारोपस्य राजभुजे
सेतुत्वारोपस्य कारणं भवति। करवाले आरोपः राजनी पूर्वाचलाभेदारोपस्य कारणं भवति। एवं राजनी मंदरारोपः यः विहितः तत्र कारणं संग्रामे अमृतसागरस्य अभेदारोपः वर्तते। इत्थम् एकः आरोपः कुंजरादौ जयादौ कुंजरत्वादेः आरोपः राजनी आलानत्वादेः आरोपस्य कारणं वर्तते। अत्र आरोप विषयस्य आरोप्यमानस्य च जयादि शब्दैः कुंजरादि शब्दैश्च बोधः भवति। अतः वाचकः भिन्नः। एकस्मिन्नेव राजभुजे आलानादीनां विविधानाम् आरोप्यमानानाम् उपमानानाम् अभेदः आरोपितः। अतः मालारूपकं तत्रापि परम्परितरूपकं तत्रापि अश्लिष्ट शब्द निबंधनम परम्परितरूपकम् अस्ति। एतद् विषये गतदिने व्यचारि पुनः इदं परम्परितरूपकम् अमालारूपम् अपि भवति। तत् उदाहृतम् अस्ति। अलौकिक महालोक प्रकाशित जगत्त्रयः स्तूयते देव सद्वंश मुक्तारत्नम् न कैर्भवान्। अत्र कश्चन कविः कंचन राजानं स्तौति। भवान् हे देव हे राजन् भवान् कैः न स्तूयते। भवतः स्तुतिः कैः न क्रियते। अर्थात सर्वे त्वां स्तुवन्ति। भवान् कीदृशः तो अलौकिक महालोकः। अलौकिकश्चासौ लोकोत्तरश्चासौ महांश्च यः वर्तते। आलोकः दीप्तिः प्रभावः प्रतापः तेन प्रकाशितम् उद्भासितं जगत्त्रयम् लोकत्रयम् येन सह भवान् भवता लोकोत्तरेण महता आलोकेन महता प्रतापेन अथवा आलोकः यशः तो महता यशसा प्रकाशितं लोकत्रयम् भवतः यशसा भवतः प्रतापेन लोकत्रयं प्रकाशितं वर्तते। पुनः भवान् कीदृशः सद्वंश मुक्तारत्नम्। अत्र
सद्वंश इति शब्दः श्लिष्टः वर्तते। संश्च असौ वंशः सद्वंशः एवं सद्वंश शब्दः सत्कुलस्य बोधकः भवति। सद्वंश शब्दस्य अर्थः सत्कुलं वर्तते। अपरः अर्थः वर्तते संश्चासो वंशः वेणुः बांस इति भाषायाम् उच्यते। तर्हि सद्वंश शब्दः अत्र नानार्थकः। अस्य हि सत्कुलं सद्वेणुश्च अर्थोऽस्तः। अत्र सद्वंशः एव सद्वंशः इति सद्वंश शब्द बोध्ये सत्कुले सद्वंशस्य सद्वेणोः अभेदः आरोपितः वर्तते कि भवतः सत्कुलं सद्वेणुना अभिन्नं वर्तते। यथा सद्वेणुः कदाचिदपि उच्छिन्नः न भवति, निरन्तरं प्रवर्धमानः भवति, तथैव भवदीयं सत्कुलम्। अतः सद्वेन्वभिन्नः सद्वेन्वभिन्नं यत् सत्कुलं वर्तते इति अर्थः भवति। सद्वंशः सत्कुलम् एव सद्वेणुः। तत्र मुक्तारत्नम् कवि संप्रदाये मौक्तिकानाम् उद्भवः अनेकेषु पदार्थेषु वर्णितः। तत्र वेणुः अपि मौक्तिकस्य उत्पत्तेः स्थानं स्वीकृतं वर्तते। यथा सद्वेणोः मुक्तारत्नं मौक्तिकरूपं रत्नम् उत्पद्यते, तथैव सत्कुलात् भवान् उत्पन्नः इति अभिप्रायः भवति। सद्वंश मुक्तारत्नं भवान् रत्न शब्दः नित्यनपुंसकलिङ्गः अजहल्लिङ्गः। तेन भवान् इत्यस्य विशेषणत्वेपि तत्र न पुंस्त्वं वर्तते। सद्वंश मुक्तारत्नाभिन्नः भवान्। अत्र सत्कुले सद्वेणोः अभेदारोपः कारणं वर्तते। यद्वशात् राजनि मुक्तारत्नस्य अभेदः आरोपितः। यदि राज्यः सत्कुलं सद्वेणुः उच्यते, तर्हि सद्वेणोः मुक्तारत्नस्य उद्भवात् राजनी अपि मुक्तारत्नाभेदः
आरोपनीयः। एवं सद्वंश रूप श्लिष्ट शब्देन आरोप विषयस्य सत्कुलस्य आरोप्यमानस्य सद्वेनोश्च कथनं वर्तते। सद्वंश रूपैक शब्द वाच्यत्वं सत्कुले सद्वेनौ अपि वर्तते। एवं एकेन पदेन सत्कुलस्य आरोप विषयस्य उपमेयस्य एवं आरोप्यमानस्य सद्वेनोश्च अभिधानात् अत्र श्लिष्ट परम्परितं रूपकं वर्तते। किंतु अत्र तत् रूपकं मालारूपं नास्ति। यतो हि सत्कुलरूपे एकस्मिन् उपमेये एकस्य सद्वेनोः अभेदः आरोपितः। एकस्मिन् सत्कुले सद्वेनुत्वम् आरोपितं वर्तते। एवं भवच्छब्दबोध्ये एकस्मिन् उपमेये एकस्यैव मुक्तारत्नस्य अभेदः मुक्तारत्नत्वस्य अभेदः मुक्तारत्नत्वस्य आरोपः वर्तते। अतः अमालारूपम् एतत् परम्परित रूपकं वर्तते। पुनः यत्र अमालारूपं रूपकं भवति तत्र क्वचित् आरोप विषयस्य आरोप्यमानस्य च भिन्नाभ्यां शब्दाभ्याम् उपस्थिति भवति। तदुदाहृतं निरवधि च निराश्रयं च यस्य स्थितं अनिवर्तित कौतुक प्रपंचम प्रथम इह भवान् स कूर्ममूर्तिः जयति चतुर्दश लोकवल्ली कंदः। अस्य पद्यस्य द्विधा व्याख्यानं वर्तते। एकं भगवत्परमेव वर्तते, अन्यत् राजपरमपि वर्तते। किंतु भगवत्परं व्याख्यानम् अत्र उपस्थाप्यते। जयति सर्वोत्कर्षेण वर्तते। जी धातुः द्विधा वर्तते। एकः सकर्मकः अपरः अकर्मकः। जी अभिभवे इति सकर्मकः धातुः। अस्य प्रयोगः भवति रामः रावणं जयति। अनेन सकर्मकेन जी धातुना रामे रावण प्रतियोगिकः उत्कर्षः प्रतीयते कि रावणात् रामः उत्कृष्टः। अतएव रामः रावणं
जितवान अथवा जयति, किंतु यदा जी जये इति अकर्मकस्य धातोः प्रयोगः तदा सर्वापेक्षया जयकर्तरि उत्कर्षः प्रतीयते, यथा उच्यते रामः जयति। अत्र अकर्मकः, तो एतादृशः अकर्मकः जी जये इति धातुः यत्र प्रयुज्यते तत्र जयकर्तरि सर्वेभ्यः अपि पदार्थेभ्यः उत्कर्षः प्रतीयते। एतत् काव्यप्रकाशस्य मंगलश्लोकस्य व्याख्यातः ज्ञायते। तत्र उक्तं वर्तते नियतिकृत नियमरहिताम् इति भारती जयति। कम जयति इति कर्मणोपात्तम्। एवमेव अत्र वर्तते स भगवान् कूर्ममूर्तिः, धृतकूर्ममूर्तिः, कूर्मावतारः स भगवान्। अत्र स भवान् जयति। अत्र कश्चन भक्तः विष्णुं स्तौति। स भवान् विष्णुः कूर्ममूर्तिः जयति। यस्य भगवतः भवतः स्थितं, स्थितिः निरवधि वर्तते। तव स्थितिः कियन्तं कालं वर्तते इति वक्तुं न शक्यते। असीम स्थितं वर्तते भवान् नित्यः। तो यस्य भवतः निरवधि अवधेः निष्क्रान्तं निरवधि स्थितं वर्तते। यस्य स्थितं निराश्रयं वर्तते, आश्रयात् निष्क्रान्तं वर्तते, आश्रयहीनं वर्तते। यतः भवानेव आश्रयः। पुनः कीदृशं स्थितम्? अनिवर्तित कौतुक प्रपंचम्। यत्र स्थिते कौतुकानां नाना क्रीडारूपाणां संसाराणां प्रपंचः निरन्तरं प्रवर्तमानः भवति, न निवर्तितः वर्तते। कौतुकानां प्रपंचः विविध क्रीडानाम् अथवा विविधावतार रूपाणां क्रीडानां प्रपंचः विस्तारः। येन यस्मिन् वा एतादृशं भावत्कं स्थितं वर्तते स एतादृशः कूर्ममूर्तिः भवान् प्रथमः। कूर्ममूर्तिः प्रथमः भवान् जयति। कीदृशः? चतुर्दश लोकवल्लीकन्दः। 14 ये लोकाः सन्ति, ते 14 लोकाः यद्यपि संख्यावाचकस्य कर्मधारयः न भवति, संज्ञायामेव भवति इति 14 लोकी इति शब्दः भवेत्। यथा त्रयाणां लोकानां समाहारः त्रिलोकी, तथैव 14 लोकी स्यात्। किन्तु 14 लोक इति शब्दः
प्रयुक्तः अतः यत्र मध्यम पद लोपी समासः आश्रयणीयः चतुर्दश संख्यकाः ये लोकाः सन्ति भुवनानि सन्ति तानि एव चतुर्दश संख्यकाः लोकाः एव वल्लयः सन्ति लताः सन्ति यथा लतानां शाखा प्रशाखाभिः नाना विस्ताराः भवन्ति तथैव चतुर्दश लोकाः नाना प्रकारेण नानाविध स्थावर जंगमात्मकत्वेन विस्तीर्णाः भवन्ति अतः चतुर्दश लोकाः वल्ल्यः सन्ति लताः सन्ति तर्हि चतुर्दश लोकाः एव वल्ल्यः तासां चतुर्दश लोकवल्लीनां भवान् कूर्ममूर्तिः विष्णुः कंदः वर्तते कंदः मूलं वर्तते यथा लतानां मूलं भवति एकस्मिन् मूले स्थिताः लताः अथवा एकस्मिन् मूले स्थिता काचन लता नाना शाखा प्रशाखाभिः विविधाः दिशः व्याप्नोति तथैव इमे चतुर्दश लोकाः सन्ति एतादृशः भवान् सर्वोत्कर्षेण वर्तते यः सर्वोत्कृष्टः भवति तं प्रति सर्वे नताः भवन्ति सर्वान्तर्भूतः अहमपि भक्तः अतः अहमपि भवन्तं प्रणमामि इत्याशयः। अत्र चतुर्दशसु लोकेषु वल्ल्यभेदः लताभेदः आरोपितः तर्हि चतुर्दश लोकाः यदि वल्ल्यः सन्ति तर्हि तेषां मूलं किं वर्तते तर्हि मूलत्वेन किमपि वक्तव्यम् अतः कंदशब्देन मूलाभेदस्य आरोपः अत्र वर्तते अथवा भगवती कंदाभेदः यदि मूलाभेदः आरोपितः तर्हि मूलात् लताः वृक्षाश्च उद्भवन्ति अतः अस्मात् भगवद्रूपात् मूलात् काः वल्ल्यः भवन्ति इति वल्लीरूपत्वेन कश्चित् पदार्थः वक्तव्यः भवति। एवं अत्र चतुर्दश लोकरूपे उपमेये वल्ल्यभेदारोपः यः वर्तते स भगवती कंदाभेदारोपस्य कारणं भवति। एवमपि वक्तुं शक्यते यत् भगवती कंदाभेदस्य आरोपः चतुर्दशसु लोकेषु वल्ल्यभेदारोपस्य कारणं भवति। एवं यत्र कश्चन आरोपः
अन्यस्य आरोपस्य कारणं भवति तत्र परम्परितनामकं रूपकं भवति। अत्र हि आरोपयोः मध्ये कार्यकारणभावरूपा परंपरा संजाता भवति। इत्थं रूपकं सांगं भवति, निरंगं भवति, परंपरितं च भवति। सांगं रूपकं द्विधा समस्त वस्तु विषयम् एक देश विवर्ति च, निरंगम रूपकम शुद्धम मालारूपम च, परंपरित रूपकम चतुर्धा भवति। पूर्वं श्लिष्ट शब्द निबंधनम, पुनः अश्लिष्ट शब्द निबंधनम, पुनः प्रत्येकम मालारूपम अमालारूपम चेति संकलय्य रूपकस्य अष्टौ भेदाः काव्यप्रकाशे प्रतिपादिताः। चतुर्दशलोकवल्लीकन्दः इत्यनन्तरं लिखितं वर्तते। इति च अमालारूपमपि परंपरितं रूपकं भवति। एवं रूपकस्य विवरणं परिपूर्णं भवति। अन्ते मम्मटः प्रतिपादयति केचन रसना रूपकमपि स्वीकुर्वन्ति, यथा केचन रसनोपमां स्वीकुर्वन्तः आसन्, तथैव रसनारूपकम् अपि भवति। तत् रूपकं भेदत्वेन पृथक् भेदत्वेन न लक्षणीयम्। ये अष्टौ रूपक भेदाः उक्ताः ततः भिन्नं कश्चन वैचित्र्य विशेषः चमत्कार विशेषः अत्र न संभवति। तत्र रसनारूपकस्य संभावना यत्र पद्ये भवति तत्पद्यम् उच्यते किसलैकरैर्लतानां करकमलैः कामिनां मनोजयति नलिनीनां कमलमुखैः मुखेन्दुभिः योषितां मदनः। मदनः यह वर्तते कामदेवः। असौ कामदेवः कामिनां योषितां स्त्रीणां च मनः जयति, मनः अभिभवति। अत्र जी धातुः जी अभिभवे इत्यस्मिन् अर्थे प्रयुक्तः। अत्र मनः कर्मत्वेन उक्तम्। तर्हि कैः साधनैः जयति इति उच्यते। यत् लतानां किसलैकरैः जयति। लतानां ये किसलयाः सन्ति रक्तवर्णाः कोमलाः अभिनवाः ये पर्णाः सन्ति
कोमलानि यानि पत्राणि सन्ति तानि एव किसलयाः एव अथवा किसलयानि एव कराः। मयूरव्यञ्जकादि समासः। तर्हि किसलय रूपैः करैः लताः याः सन्ति तासां कराः किसलयाः सन्ति। तो लतानां किसलय करैः मनोजयति एवं कामिनां करकमलैः कामिनः ये सन्ति तेषां कररूपाणि यानि कमलानि सन्ति कराः एव हस्ताः एव कमलानि तैः कामिनां करकमलैः एवं नलिनीनां कमलमुखैः नलिनीषु तडागेषु कमलानि सन्ति तानि कमलानि एव नलिनीनां मुखानि सन्ति। तर्हि असौ मदनः योषितां मनः जयति। तत्र साधनभावं गच्छन्ति लतानां किसलयकराः कामिनां करकमलानि नलिनीनां कमलमुखानि। एभिः त्रिभिः साधनैः एवं अग्रे वर्तते मुखेन्दुभिः योषितां मुखेन्दुभिः। अत्र योषिताम् इत्यस्य अन्वयः मुखेन्दुभिः इत्यनेन करणीयं भवति तदेव सम्यक् भाति। मुखानि एव इन्दवः सन्ति आननानि सन्ति। तो योषितां मुखरूपैः चन्द्रैः एवं अत्र वर्तते मदनः मनः जयति। तो मदनेन मदनकर्तृके मनः कर्म के जये साधन भावम् एते पदार्थाः प्राप्ताः। लतानां किसलय रूपाः कराः कामिनां कर रूपानि कमलानि नलिनीनां कमल रूपानि मुखानि योषितां मुखरूपाः इन्दवश्च। एते मनोजये मदनस्य साधनानि सन्ति। एतानि शस्त्राणि सन्ति अस्त्राणि वा सन्ति। अत्र एवं दृश्यते लतानां किसलयकरैः। अत्र किसलयाः ये सन्ति ते लतासु भवन्ति। अतः किसलयाः आरोप विषयाः सन्ति उपमेयाः सन्ति। तेषु किसलयेषु कररूपस्य उपमानस्य अभेदः आरोपितः यत्र वर्तते। एवं अत्र आरोप विषयाः किसलयाः आरोप्यमानाः कराः। किंतु
कामिनां करकमलैः इति यदि उच्यते तर्हि कराः एव अत्र उपमेयभूता भवन्ति, यतो हि कामिभिः सह कराणां हस्तानामेव सम्बन्धः वर्तते। अत्र कराः आरोपविषयाः, कमलानि च आरोप्यमानानि सन्ति। एवं पूर्वं रूपके यः पदार्थः आरोप्यमाणः आसीत्, उपमानभूतः आसीत्, स एव उत्तरस्मिन् करकमलैः इति रूपके उपमेयभूतः जातः। पूर्वतनः आरोप्यमाणः अग्रे आरोपविषयत्वेन वर्णितः वर्तते। पुनः अग्रे चलामः करकमलैः इत्यत्र कमलानि आरोप्यमानानि सन्ति, किन्तु नलिनीनां कमलमुखैः इत्यत्र कमलानि एव आरोपविषयाः सन्ति, यतो हि नलिनीभिः सम्बन्धः कमलानामेव वर्तते, न तु मुखानाम्। एवं करकमलैः इत्यस्मिन् रूपके यः कमलपदार्थः आरोप्यमानः असौ तदुत्तरस्मिन् कमलमुखैः इति रूपके आरोपविषयत्वेन वर्णितः वर्तते। अत्र तृतीये रूपके मुखपदम् आरोप्यमानं वर्तते, मुखानि आरोप्यमानानि सन्ति। पुनः योषितां मुखेन्दुभिः इत्यत्र यदा गम्यते तदा मुखरूपैः इन्दुभिः इत्यत्र कमलमुखैः इति रूपके यः मुखपदार्थः आरोप्यमानः अस्ति, उपमानभूतः अस्ति, स एव अस्मिन् चतुर्थे रूपके आरोप विषयः जातः, उपमेयः जातः, यतो हि योषिद्भिः मुखानामेव वास्तवः सम्बन्धः, न तु इन्दोः। एवं अंतिमे रूपके मुखम आरोप विषयः, उपमेयः, इंदुश्च उपमानं वर्तते, आरोप्यमाणः वर्तते। तद्भेदः यत्र आरोपितः। एवं यत्र पूर्वतनस्य पदार्थस्य पूर्वतनस्य आरोप्यमानस्य उपमानभूतस्य पदार्थस्य उत्तरोत्तरम् आरोप विषयत्वे सति
उपमेयत्वे सति रसना रूपकम स्वीकृतं वर्तते प्राचीनैः। अतः पूर्व पदार्थस्य उपमेयस्य पुनः पूर्व पदार्थस्य उपमानस्य आरोप्यमानस्य पुनः उत्तरस्मिन् यत्र उपमेयीकरणं भवति पूर्वस्य उपमानस्य उत्तरोत्तर वाक्ये उपमेयीकरणं भवति तत्र रूपकालंकारः रसनारूपकम् इति उच्यते। एतद् विषये मम्मटेन उच्यते इत्यादि रसनारूपकम् न वैचित्र्यवत् इति न लक्षितम्। तत्र टीकाकाराः वदन्ति यत् अलंकारस्य प्राणभूतं तत्वं चमत्कारः, चमत्कारजनकत्वम् एव अलंकारत्वे बीजं वर्तते। उपमानं प्रसिद्धं भवति, प्रसिद्धेन अप्रसिद्धस्य सादृश्यं वर्ण्यते। अतः उपमेयः यदा उपमानाभेदेन अप्रसिद्धः पदार्थः यदा प्रसिद्ध पदार्थेन अभिन्नतया प्रतीयते तदा तत्र चमत्कारः भवति। किन्तु प्रसिद्धस्य पदार्थस्य अप्रसिद्धीकरणम् उपमानस्य उपमेयीकरणे चमत्कारः न भवति। अतः रसनारूपकं न स्वीकार्यम् इति मम्मटस्य अभिप्रायं टीकाकाराः वर्णयन्ति। प्राचीनाः पृथक् रसनारूपकं स्वीकुर्वन्ति। अत्र चमत्कारः अस्ति अथवा नास्ति प्रमाणं सचेतसाम् अनुभवः एव वर्तते। एवं काव्यप्रकाशे रूपकालंकारस्य प्रकरणं पूर्णं भवति। रूपकात् अनन्तरम् अपहनुतिः अलंकारः विचारितः वर्तते। यत्र प्रकृतस्य पदार्थस्य निषेधः भवति अप्रकृतस्य स्थापनं भवति। अत्रापि उपमानस्य अभेदः उपमेये आरोपितः भवति, किन्तु निषेधपूर्वकः यत्र अभेदः प्रतीयते निषेधः उच्यते। अतएव
अपहनुतेः लक्षणं विधीयते प्रकृतं यन्निषिध्यान्यत् साध्यते सा तु अपहनुतिः। अत्र तु पदेन व्यवच्छेदः रूपकस्य वर्तते। उपमेयं यद् भवति प्रकृतं यत् वस्तुतः वास्तवं भवति वस्तुभूतः यः पदार्थः स असत्यत्वेन वर्ण्यते अयं पदार्थः नास्ति इति। एतद् वृत्तौ लिखितम् अस्ति उपमेयम् असत्यं कृत्वा उपमानं सत्यतया यत् स्थाप्यते सा तु अपहनुतिः भवति। एतदलंकार विषये सोदाहरणं यथा काव्य प्रकाशम प्रतिपादयिष्यते। सोमवासरे अद्य एतावदेव भवतु। रूपकं पूर्णताम् एति।